तन्नो दन्ते प्रचोदयातो हे वरन्दं चतुरष्टं पाशवं कुशलारिणं गरं च वरदं हस्ते दिव्यप्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाचसं रक्तगण्डारुहृदाङ्गं रक्तपुष्पैश्वभुजं भक्त्यानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च श्रेष्ठानो प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो कृष्णाय नमो गणपतये नमः तत्र श्रीविजयो भूते अन्याश्चिन्तयन्तो माम् ये जापर्युपाश्रये तेषां नित्याभियुक्तानां योगक्षेमं वाम्यहं मित्रेतकलकल्याणां भागजनं यत्कदायते पुरगन्तमजं नित्यां भजामि शरणं हरिम् सर्वेष्वारम्भकार्येषु त्रयत्रिभुवनेश्वराः देवादिसन्तुरासिद्धे ब्रह्मेशानदाः विश्वेशं माधवं धुन्धिं दण्डपाणिं च भैरवां वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिका वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानु ब्रह्मविष्णुमहेश्वरान् सरस्वती प्रणम्यादो सर्वकामार्थसिद्धये सीताय श्रीमन् महागणाधिपतये नमः सङ्कल्पशारदो अन्तिदेवा जटराकश्चकराचारसतरूणाम्बा पुत्रासो जटरापितारो भवन्तिमानो मधियारे रेखाना युर्गन्तो आदेत्यो राजेतिरं तर्षमादेते माता सपिता सपुत्रा विश्वे देवा आदेतिरं